असंभव को संभव बनाने वाले, असीम दुखों से पीड़ित जनों को निस्सीम सुख की राह ले जाने वाले, श्रमण परंपरा के समर्थ सूर्य, बिखरी हुई चेतना को सुसंस्कारित करने वाले, ओमकारमय ध्वनि का सार बताने वाले, श्रमण वंश के कुल गौरव, मोह रूपी गहन निद्रा में सोते हुए को जागृत कर देने वाले, मेरे परम आराध्य जिन शासन सरताज संत श्रोमणी आचार्य भगवंत गुरुदेव श्री विद्यासागर जी महामुनि राज की, अध्यात्म श्रोमणी आचार्य भगवान श्री समय सागर जी महामुनि राज की जय। वात्सल्य मूर्ति अद्वितीय निर्यापक्ष मुनि योग सागर जी महामुनि राज की, अनुशासन प्रिय वीक्षण ज्ञानोपयोगी शुद्ध सिद्धांत पारंगत वात्सल्य मूर्ति महामुनि श्री निर्यापक्ष मुनि श्री संभव सागर जी महाराज की, समस्त आचार्य संघ की जय। अथ आम्नाय स्वाध्याय वेलायाम कायोत्सर्गम करोम्यहम्। मोक्षमार्गस्य नेतारं भेत्तारं कर्मभूभृतां ज्ञातारं विश्वतत्त्वानां वन्दे तद्गुणलब्धये। सम्यक् दर्शन ज्ञान चारित्राणि मोक्षमार्गः तत्त्वार्थश्रद्धानं सम्यक् दर्शनं तन्निसर्गादधिगमाद्वा जीवा जीवाश्रव बंध संवर निर्जरा मोक्षास्तत्वं नामस्थापना द्रव्य भावतस्तन्यासः प्रमाणनयैरधिगमः निर्देश स्वामित्व साधनाधिकरण स्थिति विधानतः सत्संख्या क्षेत्र स्पर्शन कालांतर भावाल्प बहुत्वैश्च मतिश्रुतावधि मनः परयय केवलानि ज्ञानम् तत्प्रमाणे आद्ये परोक्षं प्रत्यक्ष मन्यत् मतिः स्मृतिः संज्ञा चिंता विनिबोध इत्यनर्थान्तरं तदिन्द्रियानिन्द्रिय निमित्तम् अवग्रहे हावाय धारणाः बहुबहुदिक्षिप्राः निःश्रुतानुक्तध्रुवाणां सेतराणाम् अर्थस्य व्यञ्जनस्यावग्रहः न चक्षुरनेन्द्रियाभ्यां श्रुतं मतिपूर्वं द्वैनेकद्वादशभेदं भवप्रत्ययो वधिर्देवनारकाणां क्षयोक्षं निमित्तः षड्विकल्पः शेषाणां ऋजुबुलमती मनः परययः विशुद्ध्यप्रतिपादाभ्यां तद्विशेषः विशुद्धिक्षेत्र स्वामी विषयेभ्यो वदि मनः परययोः मतिश्रुतयोर्निबन्धो द्रव्येषु सर्वपर्यायेषु रूपिष्ववधेः तदनन्तभागे मनः परययस्य सर्वद्रव्यपर्यायेषु केवलस्य एकादीनि भाज्यानि युगपदेकस्मिन्नः चतुर्भ्यः मतिश्रुतावधयो विपर्ययश्च सदशतोरविशेषाद्यद्रच्छोपलब्धेरुन्मत्तवत् नैगं सङ्ग्रहव्यवहारर्जुषु शब्दसमभिरूढैवं भूतानयाः इति तत्त्वार्थसूत्रे प्रथमोऽध्यायः। औपशमिकक्षयकौ भावौ मिश्रश्च जीवस्य स्वतत्त्वमौदैकपारिणामिकौ च द्विनवाष्टादशैकविंशतित्रिभेदा यथाक्रमं सम्यक्त्वचारित्रे ज्ञानदर्शनदानलाभभोगोपभोगवीर्याणि च ज्ञानाज्ञानदर्शनलब्धयश्चतुस्त्रिपञ्चभेदाः सम्यक्त्वचारित्र्य संयमाश्च गतिकषायलिङ्गमिथ्यादर्शनाज्ञानासंयता सिद्धलेस्याश्चतुस्त्रियैकैकैकषड्भेदाः जीवभव्याभव्यत्वानि च उपयोगो लक्षणं स द्विविधोश्च चतुर्भेदः
संसारिणो मुक्ताश्च समनस्का मनस्काः संसारिणस्त्रसस्थावराः पृथिव्यप्तेजो वायु वनस्पतयः स्थावराः द्विन्द्रियादयसृषाः पंचेन्द्रियाणि द्विविधानि निर्वित्युपकरणे द्रव्येन्द्रियं लब्ध्युपयोगौ भावेन्द्रियं स्पर्शनरसान् घ्राणचक्षुः श्रोत्राणि स्पर्शरसगन्धवर्णशब्दास्तदर्थाः श्रुतमनेन्द्रियस्य वनस्पत्यन्तानामेकं कृमिपिपीलिका भ्रमरमनुष्यादीनामेकैकवृद्धानि संगिनः समनस्काः विग्रहगतौ कर्मयोगः अनुश्रेणी गतिः अविग्रहा जीवस्य विग्रहवती च संसारिणः प्राक्चतुर्भ्यः एकसमया विग्रहा एकं द्वौ त्रीन् वानाहारकः सम्मूर्छन गर्भोपपादा जन्म क्षतिशीत संवृताः सेतरामिश्राश्चैकसस्तद्योनयः जरायुजाण्डजपोतानां गर्भः देवनारकाणामुपपादः शिक्षाणां सम्मूर्छनम् औदारिकवैक्रियकाहारकतैजस्कार्मणानि शरीराणि परं परं सूक्ष्मं प्रदेशतो संख्येय गुणं प्राक्तैजसात् अनन्तगुणे परे अप्रतिघाते अनादि संबंधे च सर्वस्य तदादीनि भाज्यानि युगपदे कस्मिन्ना चतुर्भ्यः निरुपभोगमन्त्यं गर्भसम्मूर्छनजमाद्यम् औपपादिकं वैक्रियकं लब्धिप्रत्ययं च तैजस्मपि शुभं विशुद्धमव्याघाति चाहारकं प्रमत्तसंयतस्यैव नारकसम्मूर्छनो नपुंसकानि न देवाः शेषास्त्रिवेदाः औपचारिकचर्मोत्तम देहा संख्येय वर्षायुषो नपवर्तयायुषः इति तत्त्वार्थसूत्रे द्वितीयोऽध्यायः। रत्नशर्करा बालुका पंकधूमतमो महातमः प्रभा भूमयो घनाम्बुवाताकाशप्रतिष्ठाः सप्ताधोधः तासु 30 पंचविंशति 5 चैव यथाक्रमं नारकानित्याशुभतरलेशा परिणामदेहवेदना विक्रियाः परस्परोदीरिदुःखाः संक्लिष्टासुरोदीरिदुःखाश्च प्राक्चतुर्थ्याः तेषु वेक् 3 7 10 सप्तद्वस् द्वाविंशति त्रयस्त्रिंशत्सागरोपमानां परास्थितिः जम्बूद्वीप लवणोदादयः शुभनामानुद्वीप समुद्राः दुर्दुर्विष्कम्भाः पूर्वपूर्वपरिक्षेपणो बलया कृतयः तन्मध्यमेरुनाभिर्वृत्तो योजनशतसहस्रविष्कम्भो जम्बूद्वीपः भरतहैमवत् हरिविदेह रम्यकहैरण्यवतैरावतवर्षाः क्षेत्राणि तद्विभाजनः पूर्वापरायता हिमवनमहाहिमवन्निषद् नीलरुक्मिशिखरिणो वर्षधर पर्वताः हेमार्जुनतपनीय वैडूर्य रजत हेममयाः मणिविचित्रपार्श्वा उपरि मूले चतुल्यविस्ताराः पद्ममहापद्मतिकिञ्चकेशरी महापुण्डरीकपुण्डरीकाहृदादेश 10 योजनावगाहः तन्मध्ये योजनं पुष्करं तद्विगुणद्विगुणा हृदाः पुष्कराणि च तन्निवासिन्यो देव्यः श्रीहृदयकीर्तिबुद्धिलक्ष्म्यः पल्योपमस्थितयः ससामान्यपरिषत्काः गंगा सिंधु रोहित रूप्यतूला रक्ता रक्तोदाह सरितस्तन्मध्यगाः द्वयोर्द्वयोः पूर्वाः पूर्वगाः शेषास्त्वपरगाः 14 नदीसहस्रपरिवृता गंगा सिन्धवादयो नद्यः भरतः 26 देहान्ताः उत्तरा दक्षिणतुल्याः भरतैरावतयोर्वृद्धिरासौ षट्समयाभ्यामुत्सर्पिण्यवासर्पणीभ्यां ताभ्यामपरा भूमयोऽवस्थिताः एकदद्वित्रिपल्योपमस्थितयो हैमवतघारिवर्षकदैवकुरवकाः तथोत्तराः विदेहेषु संख्येयकालाः भरतस्य विष्कम्भो जम्बूद्वीपस्य 90% दुर्धातिकी खण्डे पुष्करार्धे च प्राङ्मानुषोत्तरान् मनुष्याः आर्याम्लेच्छाश्च भरतैरावतविदेहाः कर्मभूम्योऽन्यत्र देवकुरुत्तरकुरुभ्यः नृस्थितिः परावरे त्रिपल्योपमान्तर्मुहूर्ते
योनिजानां च इति तत्त्वार्थसूत्रे तृतीयोऽध्यायः। देवाश्चतुर्निकायाः आदितस्त्रिषु पीतान्तलेश्याः दशाष्टपञ्चद्वादशविकल्पाः कल्पोपपन्नपर्यन्ताः इन्द्रसामान्यत्रयस्त्रिंशपारिषदात्मरक्ष लोकपालानीकप्रकीर्णकाभियोग्यकिल्बिषिकाश्चैकशः त्रयस्त्रिंशलोकपालवर्ज्याभ्यन्तरज्योतिष्काः पूर्वयोर्द्वीन्द्राः कायप्रविचारा ऐशानात् परे प्रविचाराः भवनवासिनो सुरनागविद्युत्स्वर्णाग्निवातस्तनितो दधि द्वीपदिक्कुमाराः व्यन्तराः किन्नर किंपुरुषमहोरग गन्धर्व यक्ष राक्षस भूतपिशाचाः ज्योतिष्काः सूर्यचन्द्रमसौ ग्रहनक्षत्रप्रकीर्णकतारकाश्च मेरुप्रदक्षिणा नित्यगतयो नृलोके तत्कृतः कालविभागः बहिरवस्थिताः वैमानिकाः कल्पोपपन्नाः कल्पातीताश्च उपरि युपरि सौधर्मैशांशानत् कुमार माहेन्द्र ब्रह्म ब्रह्मोत्तरलान्तवका श्वानत प्राणतयोरारणाच्युतयो नवशु ग्रहवैयकेषु विजयवैजयन्त जयन्ता पराजितेषु सर्वार्थसिद्धौ च स्थितिप्रभासुखद्युतिलेशा विशुद्धीन्द्रियावदिवशयतोदिकाः गतिशरीरपरिग्रहाभिमानतो हीनाः पीतपद्मशुक्ललेशा द्वित्रिशेषेषु प्राग्रैवेकेभ्यः कल्पाः ब्रह्मलोकालयालौकान्तिकाः सारस्वतादित्यवहिन्यरुणगर्दतोयतुषिता व्याबाधारिष्टाश्च विजयादिषु द्विचरमाः औपपादिकमनुष्ये योनयः स्थितिरसुरनागशेषाणां सागरूपं त्रिपल्योपमार्धहीनमता सौधर्मैशानयोः सागरोपमे सानत्कुमार माहेन्द्रयोः सप्त त्रिसप्तनवैकादशत्रयोदश पञ्चदशविरधिकानि तु आरणाच्युता दूर्ध्वमेकैकेन नवशु ग्रैवेयकेषु विजयादिषु सर्वार्थसिद्धौ च अपरापल्योपमधिकं परतः पूर्वानन्तरा नारकाणां च द्वितीयादिषु दशवर्षसहस्राणि प्रथमायां भवनेषु च व्यन्तराणां च परापल्योपमधिकं ज्योतिष्काणां च तदष्टभागो परा लौकान्तिकानामष्टौ सागरोपमाणि सर्वेषाम् इति तत्त्वार्थसूत्रे चतुर्थः। अजीवकाया धर्माधर्माकाशपुद्गलाः द्रव्याणि जीवाश्च नित्यावस्थितान्यरूपाणि रूपिणः पुद्गलाः आकाशादेकद्रव्याणि निष्क्रियाणि च असंख्येयाः प्रदेशा धर्माधर्मैकजीवानाम् आकाशस्यानन्ताः संख्येयाश्च पुद्गलानां नाडोः लोकाकाशेव गाः धर्माधर्मयोः कृत्स्ने एकप्रदेशादिषु भाज्यः पुद्गलानाम् असंख्येयभागादिषु जीवानां प्रदेशसंहारविसारपाभ्यां प्रदीपवत् गतिस्थित्युपग्रहौ धर्माधर्मयोरुपकाराः आकाशस्यावगाहः शरीरवाङ्मनः प्राणापानाः पुद्गलानां सुखदुःखजीवितमरणोपग्रहाश्च परस्परोपग्रहो जीवानां वर्तनापरिणामक्रियाः परत्वापरत्वे च कालस्य स्पर्शरसगन्धवर्णवन्तः पुद्गलाः शब्दबन्धसौक्ष्मस्थौल्यसंस्थानभेदतमश्छाया तपोद्योतवन्तश्च अणवः स्कन्धाश्च भेदसङ्घातेभ्योत्पद्यन्ते भेदादणुः भेदसङ्घाताभ्यां चाक्षुषः सद्द्रव्यलक्षणम् उत्पादव्यये द्रव्ययुक्तं सत् तद्भावाव्ययं नित्यम् अर्पितानर्पितसिद्धेः स्निग्धरूक्षत्वाद्बन्धः न जघन्यगुणानां गुणसाम्यश्रदिशानां द्वैधिकादिगुणानां तु बन्धेधिकौ पारणामिकौ च गुणपर्ययवद्द्रव्यं कालश्च सोऽनन्तसमयः द्रव्याश्रया निर्गुणा गुणाः तद्भावः परिणामः इति तत्त्वार्थसूत्रे कर्मयोगः स आश्रवः शुभः पुण्यश्च शुभः पापस्य
शकषाया कषाययोः साम्प्रदायिकीरया पथयोः इन्द्रियकषाया व्रतक्रियाः पञ्चचतुः पञ्चविंशतिसङ्ख्याः पूर्वस्य भेदाः तीव्रमन्दज्ञाता ज्ञातभावादिकरणवीर्यविशेषेभ्यस्तद्विशेषः अधिकरणं जीवा जीवाः आद्यं संरम्भ समारम्भारम्भ योगकृतकारितानुतानुस्किशैस्त्रिस्त्रिस्त्रिश्चतुश्चैकशः निर्वर्तिना निक्षेप संयोग निसर्गा द्विचतुर्दि त्रिभेदाः परं तत्प्रदोषनिहनवमाश्रयन्तराया साधनोपघाता ज्ञानदर्शनावरणयोः दुःखशोकतापाकृन्दनवद् परिदेवनान्यात्मपरो भयस्थानान्यषद्वेद्यस्य भूतवृत्त्यनुकम्पादानसरागसंयमादियोगः क्षान्ति शौचमिति षद्वेद्यस्य केवली श्रुतसंगधर्मदेवावर्णवादो दर्शनमोहस्य कषायो दयातीपरिणामश्चारित्रमोहस्य बहवारम्भपरिग्रहत्वं नारकस्यायुषः मायातैर्ययोनस्य अल्पारम्भपरिग्रहत्वं मानुषस्य स्वभावमार्दवं च निःशीलव्रतत्वं च सर्वेषां सरागसंयम संयमा संयमा काम निर्जरावाल्तपांसि दैवस्य सम्यक्त्वं च योगवक्रता विषंवादनं चाशुभस्य नाम्नः तद्विपरीतं शुभस्य दर्शनविशुद्धिर्विनयसम्पन्नता शीलव्रते स्वनिधिचारो वीक्षणज्ञानोपयोगसंवेगौ शक्तितस्त्याक्तपसी साधु समाधिर्वैयाव्रतकरणमर्हदाचारवौषधप्रवचनवक्तिरावश्यका परिहारणमार्गप्रभावना प्रवचनवत्सलत्वमिति तीर्थकरत्वस्य परात्मनिंदा प्रशंसे सदसद्गुणोच्छादनोद्भावने चानीचरगोत्रस्य तद्विपर्यनीचरगोत्रस्य विघ्नकरणमन्त्रायस्य इति तत्त्वार्थसूत्रे षष्ठोऽध्यायः। हिंसार्थस्तेया ब्रह्मपरिग्रहेभ्यो विरतिर्वृतं देशसर्वतोडुमहति तत्स्थैर्यार्थं भावनाः पंच वाङ्मनोगुक्तिर्यादाननिक्षेपणसमित्यालोकतपानभोजनानि पंच क्रोधलोभभीरुत्वहासप्रत्याख्यानान्यनुवीचि भाषणं च पंच शून्यागारविमोचिता वास्परोपरोधाकरणभैक्षुशुद्धिसधर्माविषंवादाः पंच स्त्रीराक्षथाश्रवणतन्मनोहराङ्गनिरीक्षणपूर्वरतान्विस्मरणव्यशिष्टरस्वशरीरसंस्कारत्यागाः पंच मनोज्ञामनोगेन्द्रियविषयरागद्वेषवर्जनानि पंच हिंसादिष्पृहामुत्रापायावत्यदर्शनं दुःखमेव वा मैत्रीप्रमोदकारुण्यमाध्यस्त्यानि च सत्त्वगुणादिक्लिश्यमानावनीयेषु जगत्कायस्वभावौ वा संवेगवैराग्यार्थं प्रमत्तयोगात् प्राणव्यपरोपणं हिंसा असदविधानमनृतम् अदत्तादानं स्तेयं मैथुनमब्रह्म मूर्छापरिग्रहः निशल्यो व्रति अगारेनगारश्च अणुव्रतो गारी दिग्देशानर्थदण्डविरतिसामायकप्रोषदोपवासोपभोगपरिभोगपरिमाणादिति संविभागव्रतसम्पन्नश्च मारणान्तिकीं संलेखनां जोषिता शङ्काकाङ्क्षा विचिकित्सानि दृष्टिप्रशंसा संस्तवाः सम्यक् दृष्टिरतिचाराः व्रतशीलेषु पंच यथाक्रमं बन्धवदच्छेदातिभारारोपणान्नपाननिरोधाः मिथ्योपदेशरहोव्याख्यानकूटले क्रियान्यासापहारशाकारमन्त्रभेदाः स्तेन प्रयोक्तदा हृतादानविरुद्धराज्यादिक्रमहीनादिकमानोनमानप्रतिरूपकव्यवहाराः परविवाहकरणे द्वरिका परिगृहीता गमनानङ्गक्रीडाकान्तिप्राभिनिवेशाः हिरण्यसवर्णधनधान्यदासीदासकुप्तभाण्डपाणातिक्रमाः ऊर्ध्वाधस्त्रयव्यतिक्रम क्षेत्रवृद्धिस्मृत्यन्तराधानानि आनयन प्रेष्यप्रयोगशब्दरूपानुपात्पोद्गलक्षेपाः कन्दर्भकौतिकोच्छिमौखर्या समीक्ष्यादिकरणोपभोग भोगानर्थक्यानि योगदुष्प्रणिधानानादरस्मृत्यनुमस्थानानि अप्रत्यवेक्षिता प्रमार्जितोत्सर्गादानसंस्तरोक्रमणानादरस्मृत्यनुपस्थानानि सचित्तसम्बन्ध जीवितमरणशंसामित्रानुरागसुखानुबन्धनदानानि अनुग्रहार्थं स्वस्याति सर्गोदानम् विधिद्रव्यदात्रीपादविशेषा तद्विशेषः इति तत्त्वार्थसूत्रे सप्तमोऽध्यायः।
मिथ्या दर्शन विरति प्रमाद कषाय योगा बंध हेतवः शकषाय त्वाज्जीवः कर्मणो योग्यान् पुद्गलानादत्ते स बन्धः प्रकृतिस्थित्यनुभव प्रदेशास्तद्विदयः आद्यो ज्ञान दर्शनावरण वेदनीय मोहनीयायुरनाम गोत्रान्तरायाः पंचनवद्वष्टाविंशति चतुर्द्विचत्वारिंशद्वि पंचभेदा यथाक्रमं मतिश्रुतावधि मनः परय केवलानां चक्षुरचक्षुरवधि केवलानां निद्रा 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 प्रचला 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 स्त्रियान् गृध्यश्च सदसद्वेदे दर्शन चारित्र मोहनीया कषाय कषाय वेदनीयाख्या स्त्री द्विनवषोडश भेदाः सम्यक् मिथ्याद तदुभयान् कषाय कषायौ हास्यरत्यरति शोकवैजुगुप्सा स्त्री पुन्नपुंसक वेदा अनन्तानुबन्ध्य प्रत्याख्यान प्रत्याख्यान संजलन विकल्पाश्चैकसः क्रोधमान माया लोभाः नारकतैर्यज्ञोन्मानुषदैवानि गतिजाति शरीरांगोपांग निर्माण बंधन संघात संस्थान सहनन स्पर्श रसगंध वर्णानुपूर्व्य गुरु लघुपघात परघाता तपोद्योतोच वास शुभ सूक्ष्म पर्याप्त स्थिराद्यय यशः कीर्ति सेतराणि तीर्थकरत्वं च उच्चैर नीचैश्च दान लाभ भोगोपभोग वीर्याणाम् आदितस्तीसृणामन्तरायश्च त्रिंशत्सागरूपं कोटिकोट्यः परास्थितिः सप्ततिर्मोहनीयस्य विंशतिर्नाम गोत्रयोः त्रयस्त्रिंशत्सागरोपमान्यायुषः अपरा द्वादश मुहूर्ता वेदनीयस्य नाम गोत्रयोरष्टौ शेषाणामन्तर्मुहूर्ता विपाकोनुभवः स यथानां ततश्च निर्जरा नाम प्रत्ययाः सर्वतो योगविशेषा सूक्ष्मैकक्षेत्रावगाः स्थिता सर्वात्मप्रदेशेष्वनन्तानन्दप्रदेशाः सद्वेद्यशोभायोर्नाम गोत्राणि पुण्यम् अतोऽन्यत् पापम् इति तत्त्वार्थसूत्रे अष्टमोऽध्यायः। आश्रव निरोधः संवरः सगुप्ति समधि धर्मानुप्रेक्षः परिसहजय चारित्रैः तपसा निर्जरा च सम्यग् योग निग्रहो गुप्तिः ईर्याभाषैषदान्निक्षेपोत्सर्गा समितयः उत्तमक्षमा मार्दवार्जौ शौच सत्य संयम तपस्त्यागा किंचन्य ब्रह्मचर्याणि धर्मः अनित्यासरण संसारैकत्वान्यत्वा शुच्याश्रव संवर निर्जरा लोकबोधि दुर्लभ धर्मा स्वाख्या तत्त्वानुचिन्तन मनुप्रेक्षाः मार्गाच्युवन्निर्जरार्थं परीषोडव्याः परीशाः श्रुतपिपासा शीतोष्णदंशमशग्नाम्या रतिस्त्रीचर्या निषद्या शय्या क्रोशवधयाचना लाभ रोग तृण स्पर्श मल सत्कार पुरस्कार प्रज्ञा ज्ञाना दर्शनानि सूक्ष्म सांपरायच्छदमस्त वीतरागयोश्चतुर्दश एकादश जिने द्वादश सांपराये सर्वे ज्ञानावरणे प्रज्ञा ज्ञाने दर्शन मोहांतराययो रदर्शनालावौ चारित्र मोहेनाज्ञारतिस्त्री निषद्या क्रोशयाचना सत्कार पुरस्काराः वेदनीये शेषाः एकादयो भाज्यायुक्पदैकस्मिन्नैकोनविंशतेः सामायिकच्छिदोपस्थापना परिहार विशुद्धि सूक्ष्म सांपराय यथाख्यातिमिति चारित्रम् अनशनावमौदर्य वृत्ति परिसंख्यान रस परिज्ञा विविक्त शय्याशंकाय क्लेशावहयं तपः प्रायश्चित्त विनय वैयावृत्त स्वाध्याय वित्सर्ग ध्यानान्युत्तरं नवचतुर्दश पंचद्विवेदा यथाक्रमं प्राग्ध्यानात् आलोचना प्रतिक्रमण तदुभय विवेक विवत्सर्ग तपस्येत् परिहारोपस्थापनाः ज्ञान दर्शन चारित्रोपचाराः आचार्योपाध्याय तपस्वी शैक्षिकज्ञान गण कुल संग साधु मनोज्ञानां वाचना प्रेक्षणानुप्रेक्षामनाय धर्मोपदेशाः बाह्याभ्यन्तरोपध्योः उत्तम सहनस्यैकाग्रचिन्ता निरोधो ध्यानमान्तर्मुहूर्तात् आर्द्ररौद्र धर्मशुक्लानि परे मोक्ष हेतु आर्तममनुज्ञस्य संप्रयोगे तद्युक्तयोगाय स्मृति समन्वाहारः तद्विपरीतं मनोज्ञस्य वेदनायाश्च निदानं च तद्विरत देश विरत प्रमत्त संयतानां हिंसानतस्तेय विषय संरक्षणेभ्यो रौद्रमविरत देश विरतयोः आज्ञापाय विपाक संस्थान विचयाय धर्म्यं शुक्ले चाद्ये पूर्वविदः परे केवलिनः पृथक्त्वैकत्व वितर्क सूक्ष्म क्रिया प्रतिपादि विपरीत क्रिया निवर्तीनि त्रिएक योग काय योगा योगानाम एकश्रय सवितर्क विचारे पूर्वे अविचारम द्वितीयं वितर्कः श्रुतं विचारोर्थ व्यंजन योग संक्रांति सम्यक दृष्टि शावक विरतानंद वियोजक दर्शन मोह शपोप शपोप शांत मोह शवक्षीण
तमसो संख्येय गुण निर्जराः पुलाक वकुश कुशील निर्ग्रंथ स्नातका निर्ग्रंथाः संयम श्रुत प्रतिसेवना तीर्थलिंगलेस्योपपाद स्थान विकल्पतः साध्याः इति तत्त्वार्थ सूत्रे नवमोऽध्यायः। मोहक्षयाच ज्ञान दर्शनावरणांतराय छ्याच केवलम बंध हेतु भाव निर्जराभ्याम कृष्ण कर्म विप्रमोक्षो मोक्षः औपशमिकादि भवत्वानां च अन्यत्र केवल सम्यक् ज्ञान दर्शन सिद्धत्तेभ्यः तदनंतर मूर्ध्वं गच्छत्या लोकान्तात् पूर्व प्रयोगाद संगत्वाद बंधच्छेदा तथा गति परिणामाच्च आविद्य कुलाल चक्रवद पालाम्बुवदेरंड बीज वदग्नि सखावच्च धर्मास्ति काया भावात् क्षेत्र काल कतिलिंग तीर्थचारित्र प्रत्येक बुद्ध बोधित ज्ञानावगाहनांतर संख्याल्प बहुत्वतः साध्याः इति तत्त्वार्थ सूत्रे दशमोऽध्यायः। अक्षरमात्र पदस्वरहीनं व्यञ्जन संधि विवर्जित रेपं साधु विरत्र मम क्षमितव्यं को न विमोहयति शास्त्र समुद्रे। दशाध्याये परिच्छिन्ने तत्त्वार्थे पठिते सति फलं स्यादुपवासस्य भासितं मुनिपुङ्गवैः तत्त्वार्थसूत्रकर्तारं गृध्यपिक्षोऽपि लक्षितं वन्दे गणेन्द्रसञ्जात मुमास्वामी मुनीश्वरं वर्धतां जनशासनं वन्दे विद्यासागरम्। इति आम्नाय स्वाध्याय वेलायां का उत्सर्गं करोमि। लेकिन 9 दिन में सभी को